अष्टमोऽध्यायः ध्यानम् ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम् ॐ ऋषिरी उवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षैतेष्वसुरेश्वरः ततः कोपापराधीना चेतः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानाम् आदिदेशः अद्यः सर्वबलैर्दैत्याः खडशीतिरुदायुधाः कम्बूनां चतुरशीतिर्निर्णयान्तु स्वबलैर्वृताः कोटिवीर्याणि पञ्चाशद् असुराणां कुलानि वै शतं कुलानि भ्रमानां निर्गच्छन्तु ममज्ञया कालकादह यदा मुर्याः कालकेयस्तथा सुराः युधाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्य सूरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यम् अतिभीषणं जाह्वन ही पूरियामास धरणी गगनंतरम ततः सिंहो महानादम अतीव कृतवान् नृपा घंटास्वनेन तन्नादम अंबिका चोपबृंहयत धनुर्जा सिंह घंटानां नादापूरित दिङ्मुखा नीनादरिभीषण ही काली जिज्ञे विस्तारिता नना तम निनादम उपसृत्य दैतेश्चन्निश्चतुर्दिशं देवी सिंहस्तथा काली सरोसहि परिवारिताः एतस्मिन्नन्तरे भूप विनशाय सुरद्विषां भावायामरसिंहानाम् अतिवीर्या बलान्विताः ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तदरूपैश्चण्डिकां ययूः यस्य देवस्य यदरूपं यथा भूषणवाहनं तद्देवहितक्षक्तिरसुराण युद्धुमाययौ हंसयुक्ता विनामाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि साभिधीयते माहेश्वरी बृखारूढा त्रिशूलवरधारिणी महाहीवालया प्राप्ता चंद्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ दैत्यान् अम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुरोपरि संस्थिता शङ्खचक्र गदा षडङ्ग खड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीं बिभ्रति तनुं नारसिंहीं नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र शटाक्षेप क्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवन्द्री गजराजो परिस्थिता प्राप्ता सहस्रनयना यथ शक्रस्तथैव सा ततः परिवृतास्ताभिर् ईशानो देवशक्तिभिः हन्यन्तामसुराः शीघ्रं मम प्रीत्याह चण्डिकां ततो देवी शरीरातु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा चाह धूम्रजटिलं ईशानमपराजिता दूता त्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहे शुम्भं निशुम्भं च दानवावत्तिगर्वितौ ये चान्ये दानवास्तत्र युद्धाया समुपस्थिताः त्रैलोक्यम् इन्द्रो लभतां देवः सन्तु हविर्भुजः यूयं प्रयात पातालं यदु जीवितुमिच्छथ बलावले पादथ चेद भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्छिवः पीषिते नवः यतो नियुक्तो दौत्येन तया देव्यः शिवः स्वयं
शिवदूति तिलोकेस्मिंस ततः साक्षातिमागता तेपि श्रुत्वा वचो दिव्याः सर्वाख्यातं महासुराः अमरसा पूरिता जगमुर् यत्र कत्यायनी स्थिता ततः प्रथममेवाग्रे शरशक्चरिष्टिवृष्टिभिः ववर्षुरुद्धतामरसास् तां देवी ममरारयः स च तान् प्रहितान् बाणान् छूलशक्ति परश्वधान चिक्षेदालीलयाध माता धनुर्मुक्तिर्महेशुभिः तस्याग्रतस्तथा काली शूलपात विदारितान् खट्वांगपोथितांश्चारिन् कुर्वति व्यचरत् तदा कमण्डलु जलाक्षेप हतवीर्यान् हतौजसः ब्रह्माणि चाकरो छत्रुन् येन येन अस्मधावती माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान जघान कौमारी तथा शक्त्यातिकोपना ऐन्द्रिकूलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारितः पृथिव्यां रुधिरौघा प्रवर्षिणः तुंडा प्रहार विध्वस्ता दंष्ट्राग्रक्षत वक्षसः वाराहमूर्त्यान्यापतंस् चक्रेण च विदारिताः नखर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंही च चाराजौ नादापूर्णा दिगंबरा चण्डाटहासैरसूराः शिवदूत्यादिभूषिताः पेतुः पृथिव्यां पातितांस् तांश्च खादथ सा तदा इति मातृगणं क्रोधं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्न शूरदेवारिसैनिकाः पलायन परान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुधो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः युयुधे स गदा पाणिरिन्द्रशक्त्या महासुरः ततश्चन्द्रीश्वभद्रेण रक्तबीजामताडयत कुलिशेन हतस्याशु बहुसुस्रावशोणितं समुतस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पातितास्तस्य शरीरद्रक्तबिन्दवः तावन्तः पुरुषा जातस्तद्वीर्याबलविक्रमाः ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्र शस्त्रपातातिभीषणं पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाता सहस्रशः वैष्णवी सम्मरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रितामसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्त्रावशम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदया दैत्यः सर्वा एवाहनत पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्या हतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघस्तेन शतशोऽसुराः तैश्चासुरास्त्रिकसम्भूतैरासुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमाजगमुरुत्तमं तान् विष्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मक्षस्त्रपात सम्भूतान् रक्तिबिन्दुन् महासुरान् रक्तबिन्दुः प्रतीक्षत्वं वक्त्रेणानेन वेगिना भक्षयन्ति चराराणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणस्त्वया चुग्रा न चोत्पश्यन्ति चापरे इत्युक्त्वा तं ततो देवी शूलेनाभिजघानतम् मुखेन कालिजगृहे रक्तबीजस्य शोणितं ततो सा वा जघानाथ गदया तत्र चण्डिकां न चस्या वेदनां चक्रे गदा पातुल्पिकामपि तस्या हतस्य देहा तु
बहुशुश्रावशोणितं यतस्तत्तद्वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गता यस्य रक्तपातन महासुराः तांश्च खादथ चामुण्डा पपौ तस्य च शोणितं देवी शूलेन वज्रेण वानरसिभिररिष्टिभिः जघान रक्तबीजं तं चामुण्डा पीतशोणितं सपपातमहि पृष्ठे शस्त्रसंग समाहतः निरक्तश्च महीपाल रक्तबीजो महासुरः ततश्च हर्षमातुलं अवापुस्त्री दशा नृप तेषां मातृगणो जातो ननरता श्रृंग मदुद्धतः ओम श्रीमार्कण्डे पुराणे सावर्णिके मनमंतरे देवी महात्मये रक्तबीजवधो नामाष्टमोऽध्यायः।